श्री गरुड़ष्टोत्तर शतनाम स्तोत्रम श्री देव्युवाच देवदेव महादेव सर्वज्ञ करुणानिधे श्रोतुमिच्छामि तार्क्षस्य नामनामष्टोत्तरं शतम् ईश्वरुवाच श्रृणु देवी प्रवक्ष्यामि गरुड़स्य महात्मनः नामनामष्टोत्तरशतम् पवित्रं पापनाशनम् अस्य श्री गरुड़नामष्टोत्तरशत महामंत्रस्य ब्रह्मार्षिः अनुष्टूप छंदः गरुड़ो देवता प्रणवो बीजं विद्याशक्तिः वेदादिः कीलकं पक्षिराज प्रत्यर्थे जपे विनियोगः ध्यानम् अमृत कलश हस्तम् कांति संपूर्ण देहम् सकल विबुध वंद्यम् वेद शास्त्रैर चिंतयम् कनकरुचिर पक्षोद धूयमानांडगोलम् सकल विश्विनाशम् चिंतये तत्पक्षिराजम् ओम वैन्तेयः खगपतिः काश्यपो अग्निर्महाबलः तप्त कांचन वर्णाभः सुपर्णो हरिवाहनः छंदोमयो महातेजा महोत्साहो महाबलः ब्रह्मण्यो विष्णुभक्तश्च कुंदेन्दुधवलाननः चक्रपाणिधरः श्रीमान् नागारिर्नागभूषणः विज्ञानदो विशेषज्ञो विद्यानिधिर्नामयः भूतिदो भुवनत्राता भूषयो भक्तवत्सलः सप्तछंदोमयः पक्षी सुरासुर सुपूजितः गजभूक कच्छपाशी च दैत्यहन्तारुणानुजः अमृतांशो अमृतवपुरानंद निधिरव्ययः निगमात्मा निराहारो निस्त्रैगुण्यो निरप्ययः निर्विकल्पः परम ज्योतिः परात्परतरः परः शुभांगः शुभदः शूरः सूक्ष्मरूपी बृहत्तनुः विशाशी विदतात्मा च विदितो जयवर्धनः दार्ढ्यांगो जगदीशश्च जनार्दन महाध्वजः सतां संताप विच्छेता जरामरण वर्जितः कल्याणदः कलातीतः कलाधर समप्रभः सोमपः सुरसंघेशो यज्ञांगो यज्ञभूषणः महाजवोजिता मित्रो मनमथ प्रियबान्धवः शंखभृच्चक्रधारी च बालो बहुपराक्रमः सुधाकुंभधरो धीमान् दुराधर्षो दुरारिहा वज्रांगो वरदो वंद्यो वायुवेगो वरप्रदः विनतानंदनः श्रीदो विजितारातिसंगुलः पतद्वरिष्ठः सर्वेशः पापहा पापनाशनः अग्निजिज्जय घोषश्च जगदहल्लादकारकः वज्रनाशः सुवक्त्रश्च मारिघ्नो मदभञ्जनः कालज्ञः कमलेष्टश्च कलीदोष निवारणः विद्युन्निभो विशालांगो विनतादास्यमोचनः स्तोमात्मा च त्रयी मूर्धा भूमा गायत्रलोचनः सामगानरतस्रग्वी स्वच्छन्दगतिरग्रणिः इतीदं परमं गुह्यं गरुड़स्य महात्मनः नामनामष्टोत्तरशतं पवित्रं पापनाशनं स्तूयमानं महादिव्यं विष्णुना समुदीरितम् इति ब्रह्मांड पुराणांतर्गतं गरुड़ष्टोत्तरशतनाम स्तोत्रं संपूर्णम्।